చెప్పండి. अस्माकं सह कुटुंबानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयु तद्वारा संक्षेम सिद्धि द्वारा यस्यां हिरण्यं विन्देयङ्गामश्वं वरुषा नमः अश्वोर्वामृतमध्यामस्ते नाथ प्रबोधने श्रियं देवीमपक्वये श्रीर्महादेवशदां कांसो अस्माभिरण्यप्राकारमार्द्राञ्जुलन्देन्द्रतान् पद्मे सदा पद्मवर्णान्तां बृहस्पतिः द्रवन्देन्द्रस्याग्निश्चराष्ट्रं धारयतां द्रवम् ओं धनुर्धराय विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्। ओम ओषधे संबंधे सोमेन दाराज्ञा यस्मे करोति ब्राह्मणस्य गुणराजन् वारयामसे। ओम हिरण्य तस्मै देवादिभ्रवन्न अयं च ब्रह्मणस्पतिः अयं महार्तसमहार्तवस्तु एतस्महोतकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तानुकूल्यता बलसिद्धिरस्तु। ओम तदेव लग्नं सदनं तदेव दाराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदेते गृहो स्मरामि। ఏమండి ఆ కూష్మాండని కొట్టండి. కూష్మాండ దేవతా గచ్చ కూష్మాండబలం మోక్షమా యజమానస్యాః मां रक्षा आयकर्ता पुष्टिकर्ता दुष्टिकर्ता वृद्धिकर्ता क्षेमकर्ता ऐश्वर्यकर्ता आरोग्यकर्ता कल्याणकर्ता भवानेना कूष्माण्डा महाधने धनं मेषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं सश्वाजाविगोरधं प्रजानां भवतमादा आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीशानां सूर्याभां श्रियमेश्वरीं ओम हिरण्यपात्रमिधो आभूर्णन्ताद्भ्योसानिधि एकधां ब्रह्मणपहरति एकदविजमानाय आयुस्तेजो दधाति मंगलनीराजनदीपन्द्रेषु